बहुलचिकुरभारं बद्धपिञ्चावतंसं चपलचपलनेत्रं चारुबिम्बाधरोष्टं मधुरमृदुलहासं मन्धरोदारलीलं मृगयति नयनं मे मुग्धवेषं मुरारेः। बहुलजलदच्छायाचोरं विलासभरालसं मधसिकिशिखालीलोत्तंसं मनोज्ञमुखाम्बुजं कमपि कमलापाकोत् अग्रप्रसन्नजगज्जितं मधुरिमपरिपाकोद्रेकं वयं मृगयामहे। परामृश्यं दूरे परिषदि मुनीनां व्रजवधूदृशां दृश्यं शश्वत्त्रिभुवना मनोहारिवपुषम् अनामृश्यं वाचमनिदम् उदयानामपि कदा दरीदृश्ये देवं दरदलितनीलोत्पलनिभम्। लीलानयनाम्बुजमधीरमुदीक्षमाणं नर्माणि वेणुविवरेषु निवेशयन्तं डोलायमाननयनं नयनाभिरामं देवं कदानुदयितं व्यतिलोकयिष्ये। लग्नं मुहुर्मनसि लम्पटसम्प्रदाये लेखाविलेखनरसज्ञमनोज्ञवेषं लज्जन्मृदुस्मितमधुस्नपिताधारांशुः आकेन्दुलालितमुखेन्दुमुकुन्दबाल्यम्।